श्रीमद् भगवद गीता का स्वर्ण शुभ संदेश। श्रीमद् भगवद गीता मानव सभ्यता का शाश्वत सार। विश्व सभ्यता, धर्म, संस्कृति, शांति एवं सुशासन हेतु अविस्मरणीय शुभ संदेश। मानव इतिहासस्य महाकाव्ये यत्र असंख्य विचारधारा दर्शनानि धर्माय च उत्तिष्ठन्ति पतितानि च तत्र श्रीमद्भगवद्गीता अद्भुतः दिव्यः शाश्वतः प्रकाशस्तंभः इति दृढः अस्ति। न केवलं संस्कृत ग्रंथ हिंदू धर्म से पवित्र शास्त्रं वा सर्वेषां मानवजातेः कृते प्रेमज्ञान कर्म संगीत से सार्वत्रिकम् अस्ति। अस्य प्रत्येकं श्लोक मानव हृदय से गभीरताया प्रतिध्वनित सुरीला स्वरः अस्ति, यस्याः अमृत भाषणे व्यक्तिगत वैश्विक संकटयोः समाधानं भवति। गीतायाः एषः सन्देशः विश्वसभ्यतायाः विकासे सुवर्णाक्षरैः अवश्य लिखितव्यः शुभः सन्देशः अस्ति। एक सभ्यता स्तंभः सनातन धर्म शाश्वत कर्तव्य 1.1। आधुनिक सभ्यता भौतिक प्रगतेः शिखरं प्राप्तवती अस्ति, परन्तु आंतरिक रूपेण सा चञ्चलः, असन्तुलितः, निस्वार्थः च भवति। गीता अस्मान् सभ्यतायाः वास्तविक परिभाषां ददाति। भौतिक सुखानां सुविधानां च संग्रहः न, अपितु धर्मस्य पालने सामूहिक जीवन पद्धतिः अस्ति। अत्र धर्मः संकीर्णार्थे कञ्चित् संप्रदाय विशेषं न निर्दिशति, अपितु क्रमन्याय करुणासत्यनीति प्रवर्धक सनातन शाश्वत सिद्धान्त निर्दिशति। श्रीकृष्ण यदा अर्जुनं युद्धाय सज्जीकरोति तदा सः न केवलं शत्रुविरुद्धं अपितु अधर्मस्य अन्यायस्य विरुद्धं अराजकतायाः विरुद्धं युद्धं कर्तुं प्रेरयति। सभ्यसमाजस्य निर्माणं स्वधर्म इत्यनेन आरभ्यते। प्रत्येकं व्यक्तिः स्वस्य स्वभावस्य क्षमतायाः च अनुसारं समाजे योगदानं ददाति। आचार्यस्य स्वधर्मः ज्ञानविभागः, वैद्यस्य स्वधर्मः सेवा, शासकस्य स्वधर्मः न्यायपूर्णं सुशासनं च प्रदातु। एषः सिद्धान्तः समाजं सन्तुलनस्य, क्रमस्य, प्रगतेः च मार्गे नेति। गीतायाः सन्देशः स्पष्टः अस्ति यत् स्वकर्तव्यं धर्मं कर्तुमर्हति पूजा योगदानं च। 2 धर्मस्य सार्वत्रिक व्याख्या। आंतरिक शुद्धता। धर्मस्य नाम्ना जगति बहुविवादः, कलहः, हिंसा च अभवत्। गीता अस्य निरर्थक संघर्षस्य मूलं कृत्वा मानवतायाः उच्चतर दृष्टिकोणं प्रददाति। भगवान् श्रीकृष्णः कथयति यत् यस्मिन् रूपेण भक्तिः मम समर्पणं करोति तदेव अहं स्वीकुर्वन् अस्मि। स कथयति ये यथा मां प्रपद्यन्ते तानस्तथैव भजाम्यहम्। यस्मिन् रूपेण मम समीपं शरणार्थम् आगच्छति अहं तं स्वीकुर्वन् अस्मि। एषः अद्वितीय सामञ्जस्यपूर्णः सन्देशः अस्ति। गीता मन्दिरेषु, मस्जिदेषु, चर्चेषु, गुरुद्वारेषु वा सीमिता न भवति, अपितु हृदयस्य मन्दिरस्य शुद्ध भावनायाः उपरि बलं ददाति। धर्मः न बाह्य धूमधाम अपितु आन्तरिकः शुद्धिः, प्रेम, सेवा, परमस्य अनन्यभक्तिः च। विश्वस्य सर्वान् धर्ममार्गान् एकस्मिन् समुद्रे प्रवहन्तः भिन्नाः नद्यः इति स्वीकुर्वति। एषा सहिष्णुता जगति सच्चाई धार्मिक सौहार्दं शान्ति च स्थापितुं शक्नोति। 3 संस्कृतिस्य मौलिक मंत्र जीवन से कला विज्ञानं च। संस्कृतिः केवलं नृत्यं, गीतं, वेशभूषाय, परम्पराय च नास्ति, जीवनं जीवितुं कला विज्ञानं च अस्ति। गीता मानवजीवनस्य सम्पूर्ण संस्कृतेः आधारग्रन्थः अस्ति। मानवजीवन से चतुर्णा पुरुषार्थाना धर्म, नैतिकता, अर्थ, धन, काम तथा मोक्ष, मुक्ति इत्येतयोः मध्ये कथं सुन्दरं सन्तुलनं स्थापितुं मार्गदर्शनं करोति। अस्मान् योगदर्शनं व्यवहारे स्थापितुं शिक्षयति। कर्मयोगः निःस्वार्थसेवां कर्तव्यं च शिक्षयति। भक्तियोगः प्रेम समर्पणं च शिक्षयति। ज्ञानयोगः तर्कन् आत्मसाक्षात्कारं च शिक्षयति। ध्यानयोगः च मनः शान्ति केन्द्रीकरणं च शिक्षयति। एतानि सर्वाणि संस्कृतस्य, सभ्यस्य, परिपक्वस्य च व्यक्तित्वस्य निर्माणाय अत्यावश्यकतत्त्वानि सन्ति। गीतायाः संस्कृतिः आत्मविकासस्य, आत्मानुशासनस्य, आत्मजागरणस्य च संस्कृतिः अस्ति, यस्याः माध्यमेन व्यक्तिः स्वस्य, परिवारस्य, समाजस्य, जगतः च प्रति स्वस्वदायित्वम् आनन्देन निर्वहितुं समर्थः भवति। 4 शांति से स्रोतः आध्यात्मिक अवस्था। जगत शांति अन्वेषयति, परंतु शांतिः बहिः न आगच्छति, अन्तः एव उत्पद्यते। एषः गीतायाः सुन्दरतम सन्देशेषु अन्यतमः अस्ति। भगवान् श्रीकृष्णः योग कर्मसु कौशलं
कर्मणा निपुणता योगः इति वदति। संगद्वेषरहितं फलकामं विना कर्तव्यं शान्तिस्य मूलमन्त्र इत्यर्थः। अद्यतने तनावपूर्णे जगति जनाय भविष्यस्य चिन्ताया अतीतानां विषये पश्चात्तापं कृत्वा वर्तमानं नाशयन्ति। गीता अस्मान् उपदिशति कर्मण्येवाधिकारस्ते मा फलेषु कश्चन भवतः केवलं कर्मणाम् अधिकारः अस्ति, तेषां फलेषु कदापि न। एतत् मुक्तिप्रदं दर्शनम् अस्ति। निर्भयपरिणामलोभसमये तस्य मनः लघु निश्चिन्तं शान्तं च भवति। एषा आन्तरिकशान्तिर्बाह्यशान्तिस्य आधारः अस्ति। केवलं शान्तिपूर्ण व्यक्तिः एव शान्तिपूर्ण परिवारं, शान्तसमाजं, शान्तिपूर्ण राष्ट्रं च निर्मातुम् अर्हति। 5 सुशासनस्य मार्गदर्शिका निस्वार्थसेवा न्यायश्च। सुशासनस्य कृते गीतायाः अपेक्षया अधिकः प्रासङ्गिकः ग्रन्थः नास्ति। गीता नेतृत्वविषये उत्तमः पाठ्यपुस्तकः अस्ति। आदर्शः शासकः नेता वा कीदृशः भवेत् इति गीतायां स्पष्टतया चित्रितम् अस्ति। निस्वार्थकर्म शासकः सेवाभावेन विरक्तः कर्माणि कुर्यात्। तस्य लक्ष्यं व्यक्तिगतलाभं शक्तिं वा न भवेत्, अपितु जनहितं भवेत्। स्थितिप्रज्ञः सुशासकः स्थिरप्रज्ञा इव भवेत्, यस्य मनः सुखदुःखेन विजयपराजयेन स्तुतिनिन्द्या च अविक्षिप्तं भवति। सः तर्केण धर्मेण च स्वभावान् नियन्त्रयति। समदर्शी भगवान् श्रीकृष्ण आत्मानं समदर्शी इति कथयति, यः सर्वान् समानरूपेण पश्यति। शासकः च सर्वेषां समं व्यवहारं कुर्यात्, धनिकं दरिद्रं च बलवान् दुर्बलम्। न्यायः अस्य मूलभूतः आधारः अस्ति।